हनुमते रक्ष रक्ष सर्वतो माम्। हनुमते रक्ष रक्ष सर्वतो माम्। पूर्वे हनुमान् कपिमुखधारी रक्षतु माम्। दक्षिणे नारसिंहवपुर्मा सदा पातु। पश्चिमे गरुडरूपवान् रक्षतु। उत्तरदिशि वराहरूपः सदा रक्षतु माम्। ऊर्ध्वे हयग्रीवविग्रहः पातु मे शिरः। अधस्तात् ब्रह्मास्त्ररूपः पातु पादयुग्मं सदा मम। अष्टदिशि रक्षतु पञ्चवक्त्रः स्वप्ने जाग्रति गच्छतः। पश्यतः शयानं पश्यन्तं हसन्तं चलन्तं सर्वदा रक्षतु हनुमान् महाबलः। अंजनीसुताय महाबलाय